ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच स्तुवतस्तस्य भगवान् दर्शयित्वा जले वपुः भूयः समाहरत्कृष्णो नटो नाट्यमिवात्मनः। सोऽपि चान्तर्हितं वीक्ष्य जलादुन्मज्य सत्वरः कृत्वा चावश्यकं सर्वं विस्मितो रथमागमत्। तमपृच्छद्धृषीकेशः किं ते दृष्टमिवाद्भुतम्। भूमौ वियतितो ये वा तथा त्वां लक्षयामहे। अक्रूर उवाच अद्भुतानीह यावन्ति भूमौ वियति वा जले। त्वयि विश्वात्मकेतानि किं मे दृष्टं विपश्यतः। यत्राद्भुतानि सर्वाणि भूमौ वियति वा जले। तन्त्वानुपश्यतो ब्रह्मन् किं मे दृष्टमिहाद्भुतम्। इत्युक्त्वा चोदयामास स्यन्दनं गान्धिनीसुतः मथुरामनयद्रामं कृष्णं चैव दिनात्यये। मार्गे ग्रामजनाराजंस्तत्र तत्रोपसङ्गताः वसुदेवसुतौ वीक्ष्य प्रीता दृष्टिन्न चाददुः। तावद्व्रजौकसस्तत्र नन्दगोपादयोऽग्रतः पुरोपवनमासाद्य प्रतीक्षन्तोऽवतस्थिरे। तान् समेत्याह भगवानक्रूरं जगदीश्वरः गृहीत्वा पाणिना पाणिं प्रश्रितं प्रहसन्निव। भवान् प्रविशतामग्रे सह यानः पुरीं गृहम्। वयं त्विहावमुच्याथ ततो द्रक्ष्यामहे पुरीम्। अक्रूर उवाच नाहं भवद्भ्यां रहितः प्रवेक्ष्ये मथुरां प्रभो। त्यक्तुं नार्हसि मान्नाथ भक्तं ते भक्तवत्सल। आगच्छयामगेहान्नः सनाथान् कुर्वधोक्षजा। सहाग्रजः स गोपालैः सुहृद्भिश्च सुहृत्तमा। पुनेहि पादरजसा गृहान्नो गृहमेधिनाम्। यच्छौचेनानुतृप्यन्ति पितरः साग्नयः अवनिज्याङ्घ्रिजुगलमासीच्छ्लोक्यो बलिर्महान्। ऐश्वर्यमतुलं लेभे गतिं चैकान्तिनान्तुजा। आपस्तेऽङ्घ्र्यवने जन्यस्त्रीन् लोकाञ्छुचयो पुनन्। शिरसा धत्तयाः सर्वस्वर्याताः सखरात्मजाः। देवदेव जगन्नाथ पुण्यश्रवणकीर्तन यदुत्तमोत्तमश्लोकनारायण नमोऽस्तु ते। श्रीभगवानुवाच आयास्ये भवतो गेहमहमार्यसमन्वितः। यदुचक्रद्रुहं हत्वा वितरिष्ये सुहृत्प्रियम्। श्रीशुक उवाच एवमुक्तो भगवता सोऽक्रूरो विमना इव। पुरीं प्रविष्टः कंसाय कर्मावेद्य गृहं ययौ। अथापराह्णे भगवान् कृष्णः सङ्कर्षणान्वितः मथुरां प्राविशद्गोपैर्दिदृक्षुः परिवारितः। ददर्शतां स्फाटिकतुङ्गगोपुरद्वारां बृहद्धेमकपाटतोरणां। ताम्रारकोष्ठां परिखादुरासदामुद्यानरम्योपवनोपशोभिताम्। सौवर्णशृङ्गाटकहर्म्यनिष्कुटैः श्रेणीसभाभिर्भवनैरुपस्कृताम्। वैदूर्यवज्रामलनीलविद्रुमैर्मुक्ता हरिद्भिर्वलभीषु वेदिषु। जुष्टेषु ज्वालामुखरन्ध्रकुट्टिमेष्वाविष्टपारावतबर्हिनादिताम्। संसिक्तरथ्यापणमार्गचत्वरां प्रकीर्णमाल्याङ्कुरलाजतण्डुलाम्। आपूर्णकुम्भैर्दधिचन्दनोक्षितैः प्रसूनदीपावलिभिः सपल्लवैः।
सवृन्दरम्भाक्रमुकैः सकेतुभिः स्वलङ्कृतद्वारगृहां सपट्टिकैः तां सम्प्रविष्टौ वसुदेवनन्दनौ वृतौ वयस्यैर्नरदेववर्त्मना द्रष्टुं समीयुस्त्वरिताः पुरस्त्रियो हर्म्याणि चैवारुरुहुर्नृपोत्सुकाः काश्चिद्विपर्यघृतवस्त्रभूषणा विस्मृत्य चैकं युगलेष्वधापराः कृतैकपत्रश्रवणैकनोपुराणां त्वाद्वितीयं त्वपराश्च लोचनम् अश्नन्त्यजेकास्तदपास्य सोत्सवा अभ्यज्यमाना अकृतोपमज्जनाः स्वपन्त्य उत्थाय निशम्य निःस्वनं प्रपाययन्त्योर्भमपोह्यमातरः मनांसि तासामरविन्दलोचनः प्रगल्भलीलाहसितावलोकनैः जहारमत्तद्विरदेन्द्रविक्रमो दृशान् ददच्छ्रीरमणात्मनोत्सवम् दृष्ट्वा मुहुश्रुतमनुद्रुतचेतसस्तं तत्प्रेक्षणोत्स्मितसुधोक्षणलब्धमानाः आनन्दमूर्तिमुपगुह्य दृशात्मलब्धं हृष्यत्वचो जहुरनन्तमरिन्दमाधिम् प्रासादशिखरारूढा प्रीत्युत्फुल्लमुखाम्बुजाः अभ्यवर्षन्सौ मनस्यैः प्रमदाबलकेशवौ दध्यक्षतैः सोदपात्रैः स्रग्गन्धैरभ्युपायनैः तावानर्चुः प्रमुदितास्तत्र तत्र द्विजातयः ऊचुः पौरा अहो गोप्यस्तपः किमचरन्महत् याह्येतावनुपश्यन्ति नरलोकमहोत्सवौ रजकं कञ्चिदायान्तं रङ्गकारङ्गदाग्रजः दृष्ट्वा याच तवासांसि धौतान्यत्युत्तमानि च देह्यावयोः समुचितान्यङ्गवासांसि चार्हतोः भविष्यति परं श्रेयो दातुस्तेनात्र संशयः स याचितो भगवता परिपूर्णेन सर्वतः साक्षेपं ऋषितः प्राह भृत्यो राज्ञः सुदुर्मदः ईदृशान्येव वासांसि नित्यं गिरिवनेचराः परिधत्त किमुद्वृत्ता राजद्रव्याण्यभीप्सथा याताशु बालिशामैवं प्रार्थ्यं यदि जिजीविषा बध्नन्ति घ्नन्ति लुम्बन्ति धृप्तं राजकुलानि वै एवं विकत्थमानस्य कुपितो देवकीसुतः रजकस्य कराग्रेण शिरः कायादपातयत् तस्यानुजीविनः सर्वे वासः कोशान् विसृज्य वै दुद्रुवुः सर्वतो मार्गं वासांसि जगृहेच्युतः वसित्वात्मप्रिये वस्त्रे कृष्णः सङ्कर्षणस्तथा शेषाण्यादत्तगोपेभ्यो विसृज्य भुवि कानिचित् ततस्तु वायकः प्रीतस्तयोर्वेषमकल्पयत् विचित्रवर्णैश्चैलेजैराकल्पैरनुरूपतः नानालक्षणवेषाभ्यां कृष्णरामो विरेजतुः स्वलङ्कृतौ बालगजौ पर्वणि वसितेतरौ तस्य प्रसन्नो भगवान् प्रादात् सारूप्यमात्मनः सृजं च परमां लोके बलैश्वर्यस्मृतीन्द्रियम् ततः सुदाम्नो भवनं मालाकारस्य जग्मतुः तौ दृष्ट्वा स समुत्थाय ननाम शिरसा भुवि तयोरासनमानीय पाद्यञ्चार्घ्यार्हणादिभिः पूजां सानुगयोश्चक्रे स्रक्ताम्बूलानुलेपनैः प्राहनः सार्थकं जन्म पावितं च कुलं प्रभो पितृदेवर्षयो मह्यं तुष्टाह्यागमनेन वा भवन्तौ किल विश्वस्य जगतः कारणं परम् अवतीर्णा विहांसेन क्षेमाय च भवाय च
न हि वां विषमा दृष्टिः सुहृदोर्जगदात्मनोः समयोः सर्वभूतेषु भजन्तं भजतोरपि तावाज्ञापयतं भृत्यं किमहं करवाणि वा पुंसोऽत्यनुग्रहो ह्येष भवद्भिर्यन्नियुज्यते इत्यभिप्रेत्य राजेन्द्रसुदामा प्रीतमानसः शस्तैः सुगन्धैः कुसुमैर्माला विरचिता ददौ ताभिः स्वलङ्कृतो प्रीतो कृष्णरामो सहानुगौ प्रणताय प्रपन्नाय ददतुर्वरदौ वरान् सोऽपि वौरेचलां भक्तिं तस्मिन्नेवाखिलात्मनि तद्भक्तेषु च सौहार्दं भूतेषु च दयां पराम् इति तस्मै वरं दत्त्वा श्रियं चान्वयवर्धिने बलमायुर्यशः कान्तिं निर्जगाम सहाग्रजः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पुरप्रवेशो नाम 41 सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।